सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। अथ षष्ठोऽध्यायः। सूत उवाच एवं सत्यवतीतेन वृता शन्दनुना किल द्वौ पुत्रौ च तया जातो मृतौ कालवशादभि व्यासवीर्यात् तु संजातो धृतराष्ट्रोऽन्ध एव च मुनिं दृष्ट्वा दकामिन्या नेत्वः सम्मीलने कृते श्वेतरूपा यदो जाता दृष्ट्वा व्यासं नृपात्मजा व्यासकोपात् समुत्पन्नः पाण्डुस्तेन न संशयः सन्तोषितस्तया व्यासो दास्या कामकलाविदा विदूरस्तु समुत्पन्नो धर्मांशः सत्यवाक्शुचिः राजे संस्थापितः पाण्डुः कनीयानभिमन्त्रिभिः अन्धत्वा धृतराष्ट्रोऽसौ नाधिकारे नियोजितः भीष्मस्यानुमते राज्यं प्राप्त पाण्डुर्महाबलः विधिरोप्यदवेदावि मन्त्रकार्ये नियोजितः धृतराष्ट्रस्य द्वे भार्यो गान्धारी सौबली स्मृता द्वितीया च तदा वैशा गार्हस्थ्येषु प्रतिष्ठिता पाण्डोरपि तदा पत्न्यौ द्वे प्रोक्ते वैदवादिभिः शौरसेनी तदा कुन्दी माद्री च मद्रशेषसा गान्धारी सुषुवे पुत्र शतं परमशोभनं वैश्याप्येकं सुतं कान्तं युयुत्सुं सुषुवे प्रियं कुन्दी तु प्रथमं कन्या सूर्यात् कर्णं मनोहरं सुषुवे पितृगेहस्था पश्चात् पाण्डुपरिग्रहः ऋषय ऊचुः किमतेत्सूतच्चित्रं त्वं भाषसे मुनिसत्तम जनितश्चत्सुतः पूर्वं पाण्डुना सा विवाहिता सूर्यात् कर्णकदं जातः कन्यायां वद विस्तरात् कन्या कदं पुनर्जाता पाण्डुना सा विवाहिता। सूत उवाच शूरसेनः सुता कुन्दी बालभावे यदा द्विजाका कुन्दिभोजेन राज्ञा तु प्रार्थिता कन्यका शुभा कुन्दिभोजेन सा बाला पुत्री तु परिकल्पिता सेवनार्थं तु दीप्तस्य विहिता चारुहासिनी दुर्वासास्तु मुनिप्राप्त चादिर्मास्ये स्थितो द्विजः परिचर्या कृता कुन्द्या मुनिस्तोषं जगामः ददौ मन्त्रं शुभं तस्यै येनाहूतः सुरस्वयं समायादित्तदा कामं पूरयिष्यति वाञ्छितं गदे मुनौ ततः कुन्दी निश्चयार्थं गृहे स्थिता चिन्तयामास मनसा कंसुरं समचिन्तके उदितश्च तदा भानु तदा दृष्टो दिवाकरः मन्त्रोच्चारं तदा कृत्वा चाकुतस्तिग्मगुस्तदा मण्डलायान्मुषं रूपं कृत्वा सर्वार्तिपेशलम् अवतारत्तदाक्षागात् समीपे रात्रमन्दिरे दृष्ट्वा देवं समायान्तं कुन्दी भानुं सुविस्मिता वेपमाना रजो दोषं प्राप्ता सद्यस्तु भामिनी कृताञ्जलिस्थिता सूर्यं बभाषे चारुलोचना सुप्रीता दर्शनेनाद्य गच्छ त्वं निजमण्डलं सूर्य उवाच आहूतोऽस्मि कथं कुन्दी त्वया मन्त्रबालेन वै न मां भजसि कस्मात् त्वं समाहूय पुरोगतं कामोऽर्थोऽस्यसिदापाङ्गी भज मां भावसंयुधं मन्त्रेणाधीनतां प्राप्तां क्रीडितुं नयमामिमिति कुन्दी उवाच कन्यास्म्यहं तु धर्मज्ञ सर्वसाक्षिन्नमाम्यहं तवाप्यहं न दुर्वाच्य कुलकन्यास्मि सुव्रता सूर्य उवाच लज्जा मे महती चाद्य यदि गच्छाम्यहं विरता वाच्यतां सर्वदेवानां यास्म्याम्यत्र न संशयः शप्स्यामि तं द्विजं चाद्ये येन मन्त्रसमर्पितः त्वां चाभिः सुभृशं कुन्दी नो चेम्नां त्वं वदिष्यति कन्याधर्मस्थिरस्ते स्या न ज्ञास्यन्ति जना किल मत्समस्तु तदा पुत्रो भविता ते वरानने इत्युक्त्वा तरणी कुन्तीं तन्मनस्कां सुलञ्जितां भुक्त्वा जगामदेवेशो वरं दत्त्वादिवाञ्छितं गर्भं ददार शुश्रोणी सुगुप्ते मन्दिरे स्थिता धात्री वेदप्रिया चैका नमादान जनस्तदा गुप्तः सत्मनिपुत्रस्तु जातश्चादिमनोहरः
कवचेनादिरम्येण कुण्डलाभ्यां समन्वितः द्वितीय इव सूर्यस्तु कुमार इव चापरः करे कृत्वा ददात्रेयी तामुवाजः सुलज्जितां कां चिन्तां करभोरुत्वाम् अधस्तेत्यत्सिदास्महं मञ्जुषायां सुदं कुन्दी मुञ्जन्दी वाक्यमब्रवीत् किं करोमि सुधार्ताहं त्यजे त्वां प्राणवल्लभं मन्दभाग्या त्यज्यामि त्वां सर्वलक्षणसंयुधं पादु त्वां सगुणा गुणा भगवती सर्वेश्वरी चाम्बिका स्थैर्यं सैव ददातु विश्वजननी कात्यायनी कामदा द्रक्ष्येऽहं मुखपङ्कजं सुललितं प्राणप्रियाहं कदा त्यक्त्वा तां भजने वने रविसुदं दृष्ट्वा यदा स्वैरिणीं पूर्वस्मिन्नभिजन्मनि त्रिजगदां मादानचाराधिरा नद्यादं पदपङ्कजं सुखकरं देव्या शिवायाश्चिरं तेनाहं सुदुर्भागास्मि सततं त्यक्त्वा पुनस्त्वां वने तपस्यामि प्रियपादकं स्मृतवती बुद्ध्या कृतं स्वयं सूत उवाच इत्युक्त्वा तं सुदं कुन्दी मञ्जुषायां धृतं किल दात्री हस्ते ददौ भीता जनदर्शनतस्तदा स्नात्वा तत्रस्ता ददा कुन्दी पितृवेश्मन्युवाससा मञ्जुषा वहमाना च प्राप्ता ह्यद्धिरथेन वै राधासूतस्य भार्या वै तयासौ प्रार्थितः सुतः कर्णोदुद्बलवान् वीरः पालितः सूतसत्मनीं कुन्दी विवाहिता कन्या पाण्डुना सा स्वयंवरे माद्री चैवापरा भार्या मद्रराजसुधा शुभां मृगयां रममाणस्तु वने पाण्डुर्महाबलः जगान मृगबुद्ध्यार्तु रममाणं मुनिं वने शब्दस्तेनस्तदा पाण्डुर्मुनिना कुपितेन च स्त्रीसङ्गं यदि कर्तासि तदा ते मरणं ध्रुवम् इति शब्दस्तु मुनिना पाण्डुशोकः समन्वितः तृप्त्वा राज्यं वने वासं चकार भृशदुःखितः कुन्दी माद्री च भार्ये द्वे जगन्मधुसखः सङ्गते सेवनार्थं सती धर्मं संश्रिते मुनिसत्तमाः गङ्गातीरे स्थितः पाण्डुर्मुनीनामाश्रमेषु च शृण्वानो धर्मशास्त्राणि चकार दुश्चरं तपः कथायां वर्तमानायां कदाचित् धर्म संसृतम् अशृणोद्वचनं जाजा सुपृष्टं मुनिभाषितम् अपुत्रस्य गतिर्नास्ति स्वर्गे गन्तुं परन्तपां येन केनाप्युपायेन पुत्रस्य जननं चरेत् अंशज पुत्रिका पुत्रः क्षेत्रगो गोलगस्तदा कुण्डसहोडकानिनः क्रीतप्राप्तस्तदा वने दत्तकेनाभिचाशक्तौ धनग्राही सुधा स्मृताः उत्तरोत्तरदः पुत्रा निष्कृष्टा इति निश्चयः इत्याकर्ण्यत्तदा प्राक् कुन्दीं कमललोचनां सुधमुत्पादयाशु त्वं मुनिं गत्वा तपोन्वितं ममाज्ञया न दोषास्ते पुरा राज्ञा महात्मना वसिष्ठा जनितः पुत्रः सौदासेनेदि मे श्रुतं तं कुन्दी वचनं प्राक् मम मन्द्रोऽस्ति कामदः दत्तो दुर्वाससा पूर्वं सिद्धिदः सर्वदा प्रभो निमन्त्रेयेऽहं यं देवं मन्त्रेणानेन पार्थिव आगच्छेत् सर्वदा सौ वै मम पार्श्वं निमन्त्रितः भर्तृवाक्येन सा तत्र स्मृतं धर्मं सुरोत्तमं संगम्य सुषुवे पुत्रं प्रथमं च युधिष्ठिरं वायोर्वृकोदरं पुत्रं जिष्णुं चैव शतक्रतोः वर्षे वर्षे त्रयः पुत्रा कुन्द्या जाता महाबलाः माद्री प्राकपतिं पाण्डुं पुत्रं मे कुरु सत्तमा किं करोमि महाराज दुःखं नाशय मे प्रभो प्रार्थिता पतिना कुन्दी ददौ मन्त्रं दयान्विता एकपुत्रप्रबन्धेन माद्री प्रतिमते स्थिता स्मृत्वा तदाश्विनौ देवौ मद्रराजसुधासुतौ नकुलः सखदेवश्च सुषुवे वरवर्णिनि एवं ते पाण्डवाः पञ्च क्षेत्रोत्पन्ना सुरात्मजाः वर्षान्तरे जाता वने तस्मिन् द्विजोत्तमाः एकस्मिन् समये पाण्डुर्माद्रीं दृष्ट्वा निर्जने आश्रमे चाधिकामार्तो जग्राहागतवैशसः मामेदि बहुधा निषिद्धोऽपि तया भृशम् आलिलिङ्ग्य प्रियां देवात् पपातद्धरणीतले यदा वृक्षगदावल्ली छिन्ने पतति वै द्रुमे तदा सा पतिता बाला कुर्वती रोदनं बहु
प्रत्यागता तदा कुन्दी रुदती बालकास्तदा मुनयश्च महाभाग श्रुत्वा कोलाहलं तदा मृदः पाण्डुस्तदा सर्वे मुनयः संशितव्रताः सः निर्भिर्विधिं कृत्वा गङ्गातीरे तदा दहन् चक्रे सखैव गमनं माद्री दत्त्वा सुतौ शिशु कुन्दै धर्मं पुरस्कृत्य सदीनां सत्यकामदः जलादानादिकं कृत्वा मुनयस्तत्र वासिनः पञ्चपुत्रयुधां कुन्दीम् अनयन् हस्तिनापुरं तां प्राप्तां च समाज्ञाय गाङ्गेयो विदुरस्तदा नगरीं धृतराष्ट्रस्य सर्वे तत्र समायुयुः च जना सर्वे कस्य पुत्रा वरानने पाण्डो शापं समाज्ञाय कुन्ती दुःखान्विता तदा तानुवाजः वै पुत्रा कुरुकुले उद्भवाः विश्वासार्थं समाहूताः कुन्त्या सर्वे सुरास्तदा आगत्य खेतदा तैस्तु कदिदं न सुधा किल भीष्मेण सत्कृतं वाक्यं देवानां सत्कृता सुधाका गदानागपुरं सर्वे तदादाय सुधान् वधूः भीष्मादय प्रीतचित्ताः पालयामासुरर्थदः एवं पार्था समुत्पन्ना गाङ्गेयनादपालिदाः इति श्रीदेवी भगवते द्वितीयस्कन्धे षष्ठोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।